ये वेदे लिखितं तस्मिन्नपो मातरिश्वा ददहति। मातरि आकाशे श्वयति चलति इति मातरिश्वः वायुः प्राणः। प्राणः भवति पंचवाहमयः, प्राणपानव्यानुदान समानमयः प्राणः। तो तमः आकाशः यदवा शून्यं पंचवाहमयम् मुच्यते। तत्कीदृशं मनः भोक्तृभोग्य रुचि घस्मरं मनः। मन एव भोग्य भोक्तृ रूपेण आत्मानं विभजति, भोक्ता एव भोग्य रूपेण सदा सर्वत्र अवस्थितः। यावत् भोक्तृभोग्य विभागः तावदेव भवति संकल्प विकल्पानां प्रसरः, अर्थात मनः। तो स एव मनः मन प्राणयोः अविनाभावः उपरि उक्तम्। एकस्मिन् श्लोके प्राणबन्धनं हि सौम्य मनः यथा शकुनी सूत्रेण प्रबद्धः दिशं दिशं पतित्वा अन्यत्रायतनमलब्ध्वा स्वबन्धनमेव उपाश्रयति, एवं प्राणबन्धनं हि सौम्य मनः। प्राणः सौम्येन मनः प्राणेन निबद्धः। यथा रज्जुना पक्षिः शकुन्तिः निबद्धः शकुनी, तदैव प्राणेन प्राणेन सूत्रात्मना मनः निबद्धः। स च मनः यत्र भोक्तृभोग्यादिरूपेण प्रसरति बहिर्प्रसरति तावत्तु संकल्प विकल्पानां प्रसरः। अंतर्मुखतया यदानीं भोक्तृभोग्य रुचिः भोक्तृभोग्य विभागः भोक्तृभोग्य वासनायाः यदानीं युगपदेव कवलीकारः भवति, अलङ्ग्रासः भवति, तो तदानीं स तमः आकाशः पंचवाहमयम् मुच्यते। अत्र मयट् अत्र कस्मिंश्चित् प्राचुर्ये अर्थे वर्तते। पंचवाहमय तमः भवति पंचवाहमयः। तो पंचवाहमय मयट् प्रत्ययः तमसि पंचवाह तत्र स्वतः शून्यस्य आकाशे तत्र किमपि न भवति, अवकाशात्मकत्वात्। तो तस्य वाह वाह पंचवाह पंचवृत्तीनां यदवा पंचप्राणानां वाहेन तत्र तमसः अनुमानं भवति। यदवा व्यापके नभसि पंचवृत्त्यात्मकः पंचवाह प्रसरति निर्निकेत पदमेति तत्र ते। आदौ सन्निकेत इत्यस्य व्याख्यानं जातम्, इदानीं निर्निकेतनं भगवत्याः निर्निकेत पदस्य अस्मिन् श्लोके निरूपणं क्रियते। निर्निकेत पदमेति तत्र ते। तत्र तस्मिन् तमसि यत्र यत्र पंचप्राणानां वाह अर्थात् प्रवहनं भवति तत्र ते कोऽप्यसौ सततमध्वरो स्वर अध्वरोत्सवः। ये अध्वरोत्साहः भवति अग्निस्थापनम् आरभ्य संकल्पम् आरभ्य पूर्णाहुतिपर्यन्तम्। तदनन्तरं मार्जनं बलिदानं विप्रभोजनम् एवं भवति तस्य आदिमध्यावसानं। किन्तु सततम् अध्वरः अस्य विमर्श अध्वरस्य विमर्शयागस्य सातत्यम् अत्र कीदृशं निर्निकेत पदे यतो हि ततः वित्थानं न भवति। एतदत्त उत्तमं सत्यं यत्र किंचित न जायते। तत्र वर्तते अंतराजायमानो बहुधा विजायते ततो विराड जायत विराजो अधिभूत। यत् किमपि जातं तत्र सृष्टि प्रक्रियायाः सृष्टि प्रक्रियाम् अनुसृत्य यत्र क्वापि ये क्रमः भवति सृष्टि उत्पत्ति स्थिति लय इत्यादीनां तत्र भवति कादाचित्कत्वम्। किन्तु अध्वरोत्सवः अस्मिन् विमर्शाध्वरे यत्र भगवत्या सह भगवती परमेश्वरेण अविनाभावम् आपन्नाः निर्निकेतपदम् इति। निकेत इति निकेत इति अस्य पर्यायः अपि भवति। निकेतनं नाम आवासः वसतिः। निकेत इति वसति पर्यायः अपि भवति। निर्निकेतपदमेति तत्र ते सन्निकेतपदात् उत्थाय सन्निकेतपदात् पदम् अतीत्य निर्निकेतपदं प्राप्नोति।
तत्र निर्निकेत इति निर्विषयत्वात् निर्निकेतं निरधिष्ठानम् इति अर्थः कृतम्। तत्र निर्निकेतं चलाचलनिकेतश्च यत्री यादृच्छिको भवेत् इत्यादि निकेत इति पदेन शरीरम् अर्थात् कुलात्मकं कुलावच्छिन्नं शरीरम् और द्वितीयं भवति कुलोत्तीर्णं रूपं। निर्निकेतपदं कुलोत्तीर्णं, सन्निकेतपदं कुलावच्छिन्नं कुलान्तर्गतं। तो तादृशं पदं यत्र भवत्याः भवति तत्र सततमध्वरं, ये अध्वर सततम् एव अध्वरं यावत् यज्ञरूप सतत अध्वरोत्सवः अपूर्वः तत्र भवति। सर्क्य कस्यापि दीर्घसत्रं समासत दीर्घं यावत् सत्राणि भवन्ति, तो तत्रापि कदाचित् तु पूर्णाहुतिः अवसानं भवत्येव। अस्याध्वरस्य सातत्यं दिक्काला अनवच्छिन्ने निर्निकेते स्वमहिम्नि अवस्थान रूप यज्ञः तत्र स्वमहिम्नि अवस्थितिर्भवति सदैव। तत्र तर्ह्येव पुरा प्रोक्तं सदा सदोदितं सततोदितं नित्यमिह सामरस्यतः तत्र षष्वदुदितं यत् सकृद्यवा भवति तस्य स्वात्मानुभूति यद्वा स्वात्मविमर्शयज्ञस्य स्वात्मनः स्वप्रकाशात्मनः परमेश्वरस्य सदैव उदयः सदैव अस्तं न भवति, उदयास्तरहितं सततोदितं। अत एव तत्र निर्निकेतपदम् अनुभूय निर्निकेतपदं प्रविश्य योध्वरः तस्य सातत्यं ततः तस्य कदानीमपि विरामः न भवति। व्युत्थानसशिक्षोन्मेष दशायाम् इति चेत् तत्र सृष्टिस्थितिसंहारे क्रमत्रयस्य तत्र तावदेव परिच्छेद्यत्वं तुरीयस्य तदतीतस्य अक्रमतः तत्र क्रमाक्रमवर्ज्यत्वात् तत्र निर्निकेतपदे अध्वरस्य सातत्यं भवति। अध्वरोत्सवः तत्र उत्सवः नाम तत्र आनंदरूप विश्रान्तिः अत्र उत्सवः। तत्र प्राणायामस्य होमरूपत्वेन अध्वरस्य अध्वरत्वम् उक्तं गीतासु। अपाने जुह्वति तत्र कीदृशः अध्वरः सततम् अत्र अजपाजपः भवति तत्र सदैव निर्निकेतपदे अध्वरं भवति सततम्। तो अत्र अपाने जुह्वति प्राणं प्राणे पानं तथा परे इति रीत्यापि प्राणापान गतिरुद्ध्वा प्राणायाम परायण। अत्र प्राणायाम गतिरुद्ध्वा इत्यस्य अर्थः लौकिके अर्थे भाष्यादौ तत्र ऋद्ध्वा कुम्भकादिभिः तस्य रोदनं भवति तन्न प्राणापानयोः गति प्राणापानो ग्रसति च समो यो मिथो ग्राससक्तः। प्राणापानयोः गतिः युगपत्येव यः ग्रसति चिदात्मना तत्र प्राणस्य अधः गमनं न भवति, अपानस्य अधोगतिर्न भवति, प्राणस्य ऊर्ध्वगमनं न भवति। उभयोः सन्धिस्थाने तत्र एकैकस्मिन् प्राणात् यावत् अपानं मुदयति तावत् भवति सपाद एक त्रुटिः मात्रा। अपानात् यावत् प्राणः उदयति तावद् भवति अपरा। एवं सार्धद्विः त्रुटिपरिमितं यत् अवकाशः तत्र भवति सातत्यं। तस्मिन् दशायाम् उभयोः युगपदेव ग्रासः भवति। तो तत् युगपदेव ग्रसनं तद्भवति किं सततोध्वरः सतत अध्वरोत्सवः। तो प्राणायामस्य होमरूपत्वेन अध्वरस्य प्राणायामः भवति प्रपञ्चस्य निषेधः और आरोपिताकारस्य निषेधः रेचकः और सर्वव्यापकस्य सर्वाधिष्ठानभूतस्य ब्रह्मणः पूरकम् और उभयोः सन्धिस्थलं भवति तत् किं नाम प्राणायामः। विदुषां प्राणायाम अज्ञानां घोणपीडनम्। ये अविद्वांसः ते केवलं नासा घोणपुटं स्पृष्ट्वा केवलं प्राणायामयोः गतिमेव रोद्धुम् इच्छन्ति। तो तत् आगमिकाः न स्वीकुर्वन्ति। उक्तं च केन क्षेमराजेन
क्षेमेन्द्रेण आसन प्राणायाम यंत्रणा त्रोटनम सुखोपायः। सुखोपायः कथं तत्र प्राणायाम आसन त्रोटनापि आसन यन्त्रणमपि त्रुट्यते। तत् कथं त्रुट्यते? आसन यन्त्रणे यस्मिन् स्थित्वा भवेदेव अजस्रं ब्रह्मचिन्तनम् आसनं सुखासनं तं विजानीयात् अन्यत् सुखविनाशनम्। प्रणाम सर। नारायण। ये उष्ट्रासनं लघुडासनं श्वानासनं कुक्कुटासनं तत्सर्वं मर्कटासनम् अत्र केवलं सुखविनाशनम् एव। तत् स्थैर्यं न भवति। मूर्धनि शीर्घासने शिरसि कथं हर्निशं तु स्थातुं न शक्नोति। यदेकं स्थास्यति घटिकामात्रं कर्पात्रस्वामिचरण एक घटिकापर्यन्तं शीर्षासनं कुर्वन् आसन् प्रत्यहं तच्च दीर्घं न भवति। स्थिरसुखम् आसनं स्थैर्यं दीर्घं यावत् स्थैर्येण यदासनं भवति। तो आसनं नाम आरोपिताकारं विहाय अधिष्ठानभूतेन चैतन्येन ऐक्यविमर्शः ऐक्यानुसन्धानं तद्भवति वस्तुतः आसनम्। एवं प्राणायामः अपि प्रपञ्चस्य रेचनं भवति। रेचकः और ब्रह्मणः पूर्णस्य सर्वव्यापकस्य ब्रह्मणः अधिष्ठानभूतस्य तत्र पूरकम् और तस्य अवरोधः तस्य अवष्टम्भः प्राणापानयोरवष्टम्भः भवति कुम्भकः। एवं विधः प्राणायामः क्रियते। शैवागमिकैः शिवयोगिभिः अन्य योगिभिश्च वेदान्तिभिश्च। तो शक्तेराद्य अधशक्तेराद्यः परिणामः प्राण इत्यागम सिद्धान्तम् अनुसृत्य मातरं स्तौति। तस्य अस्माभिः अधीतम् एव आकाशस्थल्लिङ्गात् प्राणस्थल्लिङ्गात् इति अत्र श्रीकण्ठाचार्यः अस्मद्भाष्यकाराश्च सर्वेभ्यः शिवार्गमणदीपिकाकारश्च प्राणस्थल्लिङ्गात् आकाशस्थल्लिङ्गात् इत्यत्र लिङ्गमात्रे अत्र भवति साक्षात् प्राण एव नहि। शक्तिराद्यः परिणामः प्राणः इत्यागम सिद्धान्तम् अनुसृत्य तत्र प्राण इति ब्रह्मणः स्वप्रकाशात्मनः यद्वा परमेश्वरस्य वाचकः परमेश्वरस्य लिङ्गभूतः प्राणः स्वतः प्राणस्य एव जगज्जन्मादि हेतुत्वं यद्वा परमकारणत्वं न स्वीकृतं केन। इहापि परिणाम इति पदेन परमेश्वर एव प्राणरूपेण वर्तमानः परमेश्वर एव अभिप्रेतः। शक्तेर आद्यः परिणामः प्राणः शक्तिसम्पृक्तः शिवः सशिक्षोन्मेषसम्पन्नः यथा जगज्जन्मादि परमकारणत्वं तस्य परमकारणत्वं भवति तदैव प्राणः इति आगम सिद्धान्तम् अनुसृत्य मातरं स्तौति। पठ्यताम्। पूर्णसत्त्वरजवादिहृद्गता पूर्णसत्त्वरजाधिहृद्गता धिष्ठिता त्वखिललोकवाहिनी धिष्ठितात्वखिललोकवाहिनी पंचधा वहसि शाश्वतोदया पंचधा वहसि शाश्वतोदया सिद्धसिन्धुरिव सिद्धसेविता सिद्धसिन्धुरिव सिद्धसेविता अखिल लोकवाहिनी पूर्णसत्व रज आदि हृदगता अधिष्ठिता शाश्वतोदया सिद्धसिन्धुरिव पंचधा वहसि। तत्र पंचप्रकाराणां प्राण मुख्य प्राणस्य एव तत्र प्र अप वि उत सम इत्यादि उपसर्गभेदेन तत्तत् कार्यभेदेन एकस्यैव मुख्यस्य प्राणस्य पंचधा विभागः भवति। उपरि यथा प्रोक्तं पंचप्राणाः क्व सन्ति क्व सर्पन्ति क्व पंचवाहमयमुच्यते तमः आकाशः पंचवाहमयः आकाशे पंचविधः प्राणाः प्रसरति। तो तत् कुतस्मादागतः पूर्णसत्त्वरज आदि हृद्गता पूर्णसत्त्वरज आदि हृद्गता आदिः इत्यनेन तमसः तत्र ये कस्मिन् वर्तते ये एक कश्चित् सूक्तं वर्तते तम एव आसीत् नासदीय सूक्ते सर्वादौ तम एव आसीत् अभाव एव आसीत् क्षुत्पिपासे अनुवावर्तेते। तो आदि इति पदेन तमः पूर्ण सत्वरजम तम आदि पूर्ण आत्मन्यस्य एतेषां त्रयाणां साम्यावस्था
या भगवत्या यदवा परमेश्वरस्य हृदगता या गुणत्रयाणां साम्यावस्था भवति ततः अधिष्ठिता अखिललोकवाहिनी त्वं पंचधा प्राणानां वृत्तीन् वहसि। शाश्वतोदया नाम जन्मादिरहिता अनाद्यनन्ता तो कीदृशं सिद्धसिन्धुरिव एक सिद्धसिन्धुः भवति। सिद्धसिन्धु तत्र सुदेवोऽसि वरुण यस्य ते सप्तसिन्धवः अनुक्षरन्ति काकुदम्। ये किं वर्तते? सूर्यं सुशिरामिव। अत्र यदि पंचप्राणाः त पंचनद्यः सरस्वतीम् अपीयन्ति सस्रोतसः अस्य अत्र संगतिः सम्यक् लगति। तो विराट शरीरे पंचप्राणाः पंचधा वहसि शाश्वतोदया तत्र उदयास्तमयः प्राणानां सर्वं जनयति प्राणः चेतोंशून् पुरुषः पृथक् पुरुष एव अत्र अस्मिन् प्रसंगे शक्तिरेव पंच प्राणान् प्राणानां शक्तितः प्रादुर्भावः और पंच प्राणेभ्यः अखिलं जगत् प्रादुर्भवति। सर्वं जनयति प्राणः चेतोंशून् पुरुषः पृथक्। इहापि प्राण इति पदेन प्राणस्थल्लिङ्गात् इति सूत्रानुसारेण प्राणः नाम परमेश्वर एव परमेश्वरस्य एव परमकारणत्वं। प्राणानां प्रतिभुवः किं भवति? प्रतिभुव अधमरण्यत्वादिवत् प्राणादीनाम् आकाशादीनां भवति परमकारणत्वम्। सिद्धसिन्धुरिव सिद्धिसेविता। अयं श्लोकः समष्टिरूपं विराट् शरीरं व्यष्टिरूपं च अस्माकं शरीरम् आदाय योजनीयः। विराट शरीरे पंचप्राणानां संभव अपि इति नाम व्यष्टि शरीरे पंचप्राणाः भवन्ति, विराट शरीरे सूत्रात्मा भवति। ब्रह्मांड व्यापकः सूत्रात्मा व्यष्टि ब्रह्मांडे भवति, पिंडांडे भवति लिंग शरीरं लिंग शरीराभिमानी प्राण। तथा ही तत्रापि सन्ति पंच प्राणा प्रवाह आवाह विवाह संभावाः परिवाह इति नाम भेदात्। प्रवाह वह अनति अनधातोः वहनार्थं भवति। तत्र प्रवाह प्राणः, आवह अपानः, विवाह व्यानः, संवाह समानः, परिवह पुनः प्राण इव तावत्। पर्याणः गुणत्रयात्मक प्रकृति कार्यत्वेन प्राणस्यापि तत्त्वम्। यथा च यथा यथं सात्विक राजस तामसैराहार विहारादिभिः प्राणस्य सात्विकादिगतिर्सम्भवः। ये को आसीत् प्राणस्य मधुराम्ल तिक्त कटु कषाय इत्यादीनां कफवात पित्त इत्यादि भेदेन धातूनां तत्र अन्वयः भवति प्रपञ्चसारस्य कस्मिन् ये टीकायां प्रपञ्चसारस्य टीकायाः नाम किम्? प्रयोगक्रमदीपिका। प्रयोगक्रमदीपिकायाम् अस्य विस्तरः वर्तते। एवं च प्राणस्य सात्विकगतिसिद्धये सात्विकाहार विहारे सेवा यत्नतः सम्पाद्य इति अर्थो अत्र सूच्यते। ये अस्य ये प्रासंगिकोऽयम् अर्थः अत्र उपन्यस्तम्। शब्दार्थ हेयं पूर्णेन सत्वरज आदिना गुणत्रयेण हृदगतेन अधिष्ठिता पंचवृत्ति प्राणरूपाः त्वम् अखिले लोके लोकत्रयात्मके विराट शरीरे मनुजादि शरीरे वाहिनी स्वभावतो वहन्ति शाश्वतोदया अनस्तमित प्राण देवता रूपेण उपनिषत्सु श्रुतित्वेन अहर्निशं यावत् लयं वा अविच्छेदेन उदयम् आप्नुवति सिद्धसिन्धुरिव गंगेव। सिद्धसिन्धुः गंगा पर्यायः अत्र प्रोक्तः। सिद्धसिन्धुः सिन्धुः अपि भवति। गंगेव प्राणायाम काले सिद्धये। तो गंगायाः पंचधात्मकत्वं पुराणादिषु प्रसिद्धं। जानाति वो बॉबी भट्ट जी? जी स्वामी शरण। इदानीं भगवती गंगा भगीरथेन गंगा प्रार्थिता यस्माकं पितॄणाम् उद्धाराय भवत्याः भूमौ अवतरणम् अनिवार्यं। भवती कृपया मम पितॄणाम् उद्धाराय
पृथिव्याम् अवतरतु। न भगवती कथयति मम वेगेन तु पृथ्वी विशीर्णा स्यात् अहं पातालं गमिष्यामि पृथ्वी मम वेगं संरोद्धुं न शक्नोति अतएव त्वया शिवः आराध्यते प्रसन्नः शिवः तस्य वेगं प्रतिहनिष्यति तेन तस्य जटाकटाहे अहं अ, तत्र किञ्चित् कालं यावत् जटाकटाहे स्थास्यामि। तो भगीरथः परमेश्वरं प्रार्थयति। परमेश्वरेण स्वर्गात् निपतिता गंगा परमेश्वरस्य जटाकटाहे निरुद्धा। ततः एक एव बिन्दुः भूमौ निपतितः। तस्य प्रवाहः शिवेन संवृतं भूमौ एका बिन्दुः निपतिता स च बिन्दुः सीता चक्षुष्मती अलगनंदा और पंचधा विभक्त मंदाकिनी सीता अलगनंदा चक्षुष्मती भागीरथी इति पंचधा विभज्य पृथिव्यां पंच प्रकारेण विभक्ता। तो तत्र प्राण इत्यस्य तत्र प्राणोपमा यथा प्राणः पंचधा विभजति तत्तत्कार्यानुसारेण तदैव भगवत्याः गंगाम्बिकायाः एव पंचधा प्रसरः पंचविधात्वं पंचप्राणानां सदृश एव इति कृत्वा अनेन महाकविना गंगाम्बा सिद्ध सिंधु इति गंगायाः गंगा इव अवत्र विसंगतिः भवति। सिद्ध सिंधु यदि गंगा सिंधु तो भवति पुंलिंगम। कथं दिनेश महाभाग? जी स्वामीपाद। सिद्धु सिंधु सिंधु पुल्लिंगम भवति नपुंसकम स्त्रीलिंगम वा? नहीं, सिंधु तो पुल्लिंगम अस्ति। पुल्लिंगम भवति। अत्र लिंगे वैषम्यम आयाति। यदि गंगा तर्हि सिद्ध सिद्ध सिंधुरिव। अत्र सिद्ध सिंधुः भवति सिंधुरेव। सिद्ध सिंधुरेव गंगा एव प्राणायाम काले सिद्धैः सेविता। तत्र प्राणापान समान उदान व्यानयोः पंचधा प्रवाह। प्रायशः जनेभ्यः एवमेव उह्यते यत् प्राणायामेन केवलं प्रच्छदन विधारणाभ्यां वा तत्र प्रच्छर्दनं भवति विधारणं भवति अपानस्य प्रच्छर्दनं भवति अपानस्य विधारणं भवति प्राणस्य। प्राणं भवति पूरके प्राणः प्रच्छर्दने रेचके भवति अपानः और तत्र किं कुंभके भवति व्यानः और यद् प्राणायामेन स बन्धत्रयं क्रियते तेन भवति उदानः कंठे उदानः और सर्वांगे यत् स्वेदक्लमादि भवति तेन समानः। तो प्राणायामे पंचानाम एव तावत् आयामः अर्थात् पंचानाम एव निरोधः भवति। पंचानाम एव तावत् नियमनं भवति। आयामः नाम नियमनं। तो पंच प्राणानाम एव तत्र प्राणायाम काले सिद्ध सिंधुरिव यथा सिद्ध सिंधु अत्र पंचनद्यः सरस्वतीम् अपीयन्ति सस्रोतसः। सरस्वती तु पंचधा सोदेशे भवत् सरित्। सरित् पदं भवति पुल्लिंगम। सरित् पदं तो ये महासरित् यस्मिन् यस्मात् सर्वाणि नद्यः प्रादुर्भवन्ति यस्मिश्च प्रविलीयन्ति तत् महासिन्धुः महासमुद्रः सिद्ध सिन्धुः एव अत्र सिन्धुपदेन। यदि गंगायाः स्यात् यदि गंगायाः अपि व्यापकत्वात् गंगायाः सः किम् ये किं वर्तते त्रिशतलघुदृष्टः शिरसि ते स्मर्यते महिम्नः। त्रिशतलघुदृष्टः शिरसि ते ये त्रिवलयाकारा भगवती समुद्रेण पृथ्वी भगवती एकेन बिंदुना त्रिशतमात्रेण संपूर्णं पूरिता। तो तद् भवति सिद्ध सिंधु। तो तत्र सिद्ध सिंधुरिव गंगा इव प्राणायाम सिद्ध सिंधुरिव यद्वा उपमा पृथक सिद्ध सिंधुः अपरः उपमा और गंगा इति अपरा उपमा। प्राणायाम काले सिद्धैः सेविता त्वं प्राणापान समानो दान व्यान भेदेन पंचधा वहसि प्राणसारूप्य सारूप्यं मापन्ना सती इत्येवं व्यष्टि समष्टि विधारकत्वेन प्राणरूपतया अत्र अम्बाया स्तुति।
तो अत्र अवतारक्रमेण अस्मात् पूर्वतरे श्लोके भगवत्याः आकाशात्मकः आकाशात्मकं रूपं आकाशात्मकं रूपं प्रोक्तमासीत् पूर्णसत्व न अस्य पूर्वतरे श्लोके पंचवाहमयमुच्यते तमः तमः आकाशः इदानीं तस्मिन् तमसि तस्मिन् नपो मातरिश्वा दधाति तस्मिन् अपे तस्मिन् तस्मिन् परमाकाशे आपः मातरिश्वा यद्वा मातरि आकाशे श्वयति प्रवहति इति मातरिश्वा दधाति। स्पष्टं भवति न वा बॉबी भट्टजी? जी स्वामीचरण। तो शक्ति सामरस्यापन्नस्य विश्वात्मकस्य परमगुरोः शिवस्य प्राणाध्व निरोधे विश्वलय रूपा समाधिः। प्राणाध्व निरोधे विश्वलय रूपा समाधि। अत्र विश्वलय रूपः प्राणाध्व निरोधेन कथं भवति? अस्य कृते ईश्वर प्रतिविज्ञा कारिका अध्येया। तत्र सकला भवन्ति सकला विज्ञानाकलाः भवन्ति प्राणे जागृत अवस्थायाम् और प्रलयाकलाः भवन्ति अपाने। प्रलयाकला भवन्ति प्राणे विज्ञानाकला भवन्ति अपाने और मंत्राः भवन्ति ज्ञाने उदाने मंत्राः मंत्रमहेश्वराः भवन्ति समाने मंत्रमहेश्वराः भवन्ति उदाने मंत्राः भवन्ति उदाने मंत्रमहेश्वराः भवन्ति समाने शिवः और शक्तिः भवति तुरीय तुरीयातीत दशायां शक्तिः शिवस्य। तो शक्ति सामरस्यापन्न विश्वात्मकस्य परमगुरोः विश्वलयः को भवति? उदाने समान व्याने व्याने भवति व्यान व्यान भवति तुरीयावस्था। प्राणः जागृत अपानः स्वप्नः उदानः समानः भवति सुषुप्तिः उदानः भवति तुरीयः समानः व्यानः भवति तुरीयाति। तो एष आसु अवस्थासु विश्वलय रूपा समाधिः सर्गादौ सृज्यमान प्राण्य दृष्टवशात् शक्ति समुल्लासेन परमशिवात्मक गुरुवक्तृ रूप चित्पथान मतिपूर्वकम चित्पथा रूप चित पथान मतिपूर्वक प्राणात्मनः चित्त पंथान चित्पथात मतिपूर्वक प्राणाध्वनः समुल्लासे वित्थान रूपो जगत् सर्गः। प्राणादिभ्यः जगत् सृष्टिः कथं भवति? अत्र उक्तं शक्तेः प्राणदृष्ट्या दृष्ट प्राणी अदृष्टवशात् सर्गादौ सर्वादौ प्राणः। अत्र अथर्वणश्रुति अव्यक्तोपनिषद इत्यादि रैश्च प्राणश्चाभवत् क्वचित् ब्रह्मणः अव्यक्तात् परतरे भगवतः सकाशात् ब्रह्मणः उत्पत्ति ब्रह्मणः प्राणस्य उत्पत्ति रैश्च प्राणश्चाभवत्। तो तत्र रयिः प्राणः इत्यनयोः युगपद्देव व्युत्पत्तिर्भवति। एवं सृष्टिकाले प्राणिनामदिष्टवशात् शक्तिसमुल्लासेन परमशिवात्मक गुरुवक्तृरूप चित्पन्थानमतिपूर्वकं प्राणाध्वनः समुल्लासे व्युत्थान रूपो जगत् सर्गः। प्राणातेव जगतः सृष्टिर्भवति। स च प्राणः प्राणाध्वनः समुल्लासः अत्र पंचप्राणेषु एव प्राणापान समान उदान व्यानेषु एव सृष्ट्यादि सृष्टि स्थितिलय इत्यादि क्रमः समन्वयितुं शक्यते। शक्ति समुल्लास एव एतत् प्राणाध्वनः यः समुल्लासः जगत्याः समुल्लासः प्राणिनां समष्टि प्रारब्धवशात् यत् यत् सृष्टिर्जायते तस्य तत् सर्वं समुल्लास शक्तेः एव समुल्लासः। सर्वागमोक्तम् अर्थं विवक्षन् कार्योपन्यासमुखेन स्तौति।
व्योमयानमतिमत् पुरस्सरः व्योम नमतिमत्पुरःसरः पंचधा प्रसर येष तावकः पंचधा प्रसर एष तावकः जृम्भमाण गुरुवक्त्र चित्पथो जृम्भमाण गुरुवक्त चित्पथो लासि मूर्तिरयमास्थितो जगत्। लासी मूर्तिरयमास्थितो जगत्। तो जगत विश्वाकृति ही जगदाकारेण जगदरूपेण भगवत्याः यत् मूर्ति ही या मूर्ति ही विजृंभते तस्य सा मूर्ति ही कीदृशी भवति? व्योमयानमति मतिमत् पुरस्सरम्। व्योमयानम व्योमयानम व्योमः व्योमयानम आकाशः यानम अर्थात आकाशे आकाशे यानः गत्यर्थ गतिः कस्य भवति? प्राणस्य वायोः। यस्मिन्नपो तस्मिन्नपो मातरिश्वा दधाति यस्मिंचिदाकाशे प्राणात्मकः वायुः प्रसरति। व्योमयानम मतिमत पुरस्सरः व्योमयाने अर्थात आकाशे चिद व्योमे चिद गगने मतिमत पुरस्सरः मति अत्र मति सर्गे तो मतिवत् पुरस्सरः इत्यस्य यदानीं तव सशुक्षोल्लासः यदानीं भवति सशुक्षोल्लासाय इदानीं भवत्याः मतिर्भवति प्रसरात्मिकायाः तदानीं यद्वा व्योमयानमति यानम अतिमत पुरस्सरम अतिमत अत्येति अतिमत अत्येति अत्येति तस्मिन् किं वर्तते अत्येति अत्येति नाम तद्धावतो अन्यानत्येति तिष्ठत् तस्मिन्नपो मातरिश्वा दधाति इन्द्रियाणि इन्द्रियविषयाणि तं सर्वत्र अधिष्ठानभूतस्य चिदाकाशस्य अभ्यन्तर एव सर्वं वर्तते यत्र क्वापि इन्द्रियाणि गताः धावमानाः तत्र तमेव परमात्मानं पूर्वमेव वर्तमानं दृष्टवन्तः तद्धावतो अन्यान् अत्येति तिष्ठत्। धावतः तिष्ठतेव तिष्ठन्नेव धावति। तो आकाशस्य सर्वव्यापकत्व विवेक्षया व्योमयानम आकाशस्य व्योम आकाशः तस्मिन् गच्छति इति व्योमयान प्राणादय व्योमयानम अतिमत् पुरस्सरः अत्येति तत्र तद्धावतो अन्यान् तत् प्राणानां यद्वा इन्द्रियवृत्तीनां धावतः अपि तिष्ठन् अत्येति। एकस्मिन् सर्वव्यापकत्वम् एव उपनिषत्सु सर्वव्यापकत्वम् एव एवं व्याख्यातम्। एकस्मिन् एव स्थिते वर्तमानः क्वापि अगच्छन् तद्धावतो अन्यान् अत्येति तिष्ठत् तस्मिन्नपो मातरिश्वा दधाति स क्वापि न गच्छति तिष्ठति आसीनं व्रजते दूरं शयानं याति शयानं याति सर्वतः शयानो याति सर्वतः श्रयानो याति सर्वतः जृम्भमाणः गुरुवक्त्र चित्पथो तत्कथं ज्ञायते गुरुवक्त्रात् गुरुमुखात् एव तस्य जृम्भणं भवति। तत्र शास्त्रमुखेन केवलं किं प्रोक्तं भगवता जिज्ञासुरपयोगस्य शब्दब्रह्माति वर्तते। शब्दब्रह्म नाम यत्केवल वेदपाठादिभ्यः तत्र अक्षरग्रहण पदार्थग्रहण तात्पर्यग्रहण इत्यादि पद्धतिम् अनुसृत्य वेदस्य महातात्पर्यमेव तावत् निश्चीयते न तु स्वात्माभेदेन अभ्युपगम्यते। स्वात्माभेदेन अभ्युपगमः भवति गुरुवक्त्रेण। गुरुश्च पुनः कीदृश येन स्वयं स्वात्माभेदेन अभ्युपगतं स्यात्। पुस्तके एवं लिखितं त्वमपि एवमेव भावय तत् न भवति गुरुवक्त्रम्। तत्रापि जृम्भमाण गुरुवक्त्र चित्पथोल्लासी मूर्तिः या मूर्तिः गुरोः वक्त्रात् गुरोः गुरुमुखात् तत्र गुरुमुखः भवति उन्मनी अवस्था समनी अवस्थां प्राप्तः भवति ये मम एवं ये मम मतं यत् गुरुवक्त्रं भवति उन्मनी अवस्था समनी अवस्था भवति शिष्यकरणं। तो कर्णात् कर्णोपदेशेन संप्राप्तम् अवनीतलम् एवं परंपरया गुरुवक्त्रात् जृम्भणा चित्पथा समनी इत्यादि दशासु प्राप्तः उल्लसित मूर्ति भगवत्या यद् विश्वाकृतिः विश्वरूपेण भगवत्याः या मूर्ति आविर्भवति
नो चेत् शास्त्रेभ्यः यद् लिखितं यद्वा परम्परा यद् ज्ञातं चक्षुषा द्रष्टुं न शक्यते। ये बहिर्मुखतया ये यानादिभिः दूरवीक्षणयन्त्रादिभिः ये सृष्टेः परम्पारं प्राप्तुम् इच्छन्ति तेभ्यः किं प्राप्तुं शक्यते? न तत्र हन्ति इदन्ताभ्यन्तर एव तेषां गतिर्भविष्यति। तो अहन्ता परामर्शं विना इदन्तायाः परम्पारं प्राप्तुं न शक्यते। यावदिदन्तायाः अशेषतः हन्तायां लोपः न भवति तावत् विश्वस्य विश्वं कीदृशं तस्य कीदृशं दैर्घ्यं तत्र विश्वे किम् अन्तर्भूतं किं बहिर्भूतम् इति ज्ञातुं न शक्यते। केवलं विश्वे विश्वस्य एकस्मिन् देशे स्थित्वा विश्वस्य अपरः देशः अधिगन्तुं शक्यते। उचितपथोल्लासी विश्वस्य विश्वात्मिका भगवत्याः यद् विश्वात्मकत्वं विग्रह विश्वमूर्तिः सा मूर्तिः केवलं गुरुवाक्वचांसि विश्वस्य एव भवति। ईदृशं व्याहृत्यात्मकं वा पंचभूतात्मकं वा षट्त्रिंशत्तत्त्वात्मकं वा षडद्ध प्रपञ्चात्मकं वा कीदृशं विश्वम् इति स्वगुरुक्रमम् अनुसृत्य गुरोः वक्त्राद् विश्वस्य यत् रूपं निश्चीयते अधिगम्यते तदेव भवति विश्वम्। कथं रामचंद्र शर्मा महोदय? आचार्य एवमेव आचार्य एकदम तो एवमेव। विश्वस्य अत्र अतीव शोभनं लिखितं शास्त्रे गुरु वक्त चित पथोल्लासी गुरुवक्त्र वक्त्रस्य यत् चैतन्यपन्थानं तत्र उल्लसति जगन्मूर्तिः। अयं सही जगन्मूर्तिः आस्थितः। यद्वा अयं मूर्तिम् आस्थितः जगत् मूर्तरूपाया भगवत्यां जगत् स्थितः। यद्वा मूर्तिरेव जगदाकार एव। सर्वमयी देवी सर्वं देवी मयं जगत् अतोऽहं विश्वरूपां तां त्वां नमामि परमेश्वरीम् इत्यपि गुरुवक्त्रात् एव ज्ञातम्। सत्यं स्वानुभवेन केन ज्ञातुं शक्यते। वेदसा ऋषिणा यदानीं सुरधः अपरः कः आसीत् समाधिः प्रबोधितौ सुरधसमाधिः तत्र तैः मेधा ऋषेर्मुखात् गुरुवक्त्रात् एव जगतः भगवत्याः विग्रहात्मकत्वं निश्चितं ज्ञातम्। एवम् आचार्य आचार्यमूर्तिस्थः शिव एव। परमशिवदृङ्मात्र विषयः क्वचित् एकस्मिन् आन्ध्रलहर्यां वर्तते। भगवत्याः विश्वात्मकं रूपं लावण्यं सौन्दर्यं माधुर्यं तत् केवलं येन केनापि विश्वान्तरवर्तिना परिचिन्नेन प्रमात्रेण सम्यक् अधिगन्तुं न शक्यते। एवम् तत् आचार्य परमशिष्टृङ्मात्र विषयः प्रपञ्चोत्तीर्णेन शिवेन एव प्रपञ्चस्य सौन्दर्यम् अधिगन्तुं शक्यते। एवम् उत्तम प्रपञ्चस्य सौन्दर्यं द्रष्टुं शक्यते। आचार्य दर्शयितुं च। तो अयं तावकः पंचधा प्रसरो व्युत्थाने जगत् स्वकार्यम् आस्थित उपादानत्वेन तत्र अनुगतः। सुबहुशः श्रुतं च प्राणस्य जगत्सृष्टत्वम् उपनिषत्सु प्राणस्तथानुगमात् इति सूत्रा भाष्ये च प्रपञ्चितं प्राणस्य सृष्टत्वं सविकार विश्वानुगतं गतत्वं च इति। अत्र प्राणस्तल्लिङ्गात् इत्यस्य शिवार्गमणिदीपिकामनुसृत्य तल्लिङ्गात् तत्र प्राणस्य जगज्जन्मादिहेतुत्वं प्राणस्य परमकारणत्वं केवलं तद्भवति अभेदात् एव। यतो हि प्राणात् अभिन्नः खलु परमेश्वरः अतएव परमेश्वरेण यत्कृतं परमेश्वरस्य परमकारणत्वं तत्र प्राणस्यापि परमकारणत्वेन तत्र ये उक्तम् अधमरण्यत्वात् प्रतिभव अधमरण्यत्वादिवत् प्राणादीनामपि परमकारणत्वमिति स्वीक्रियते। किन्तु अत्र प्रपञ्चितं सूत्रभाषे च प्रपञ्चितं प्राणस्य स्रष्टृत्वं स्वविकारविश्वानुगतत्वं चेति। प्राणो ब्रह्म कं ब्रह्म खं ब्रह्म कं खं ब्रह्मेति इति महावाक्येपि तत्र प्राण इति पदस्य परमेश्वर एव तावत् ये किं भवति
निर्देशः क्रियते श्रुत्या। तथा च एतादृशविस्मयावह व्यापारवत् प्राणपञ्चकप्रकृतित्वेन मातुः स्तुति इयम् एवम् उपपद्यत इति बोध्यम्। अत एव प्राणः, तो प्राणस्य मातुः स्तुतिरयमेव उपपद्यत। प्राणस्य एक वाराही स्तोत्रं वर्तते, वाराही त्वमशेष जन्तुषु पुनः प्राणात्मिका स्पन्दसे। प्राणस्य सर्वव्यापकः वाराही भगवती, सा सर्वजन्तुषु आब्रह्मस्तम्भ पर्यन्तेषु प्राणात्मरूपेण पंचधा प्राणस्य प्रसररूपेण। अत्र यद्यपि आद्याकुलेनोऽयं ग्रन्थः, तथापि ये अत्र श्रीकुले वाराही तत्र पुत्रिणी भगवत्याः प्राणात्मकत्वं प्रतिपाद्यते। तो तत्र भगवत्याः प्राणपञ्चकप्रकृतित्वेन मातुः स्तुतिः इयमेव उपपद्यत इति बोध्यम्। शिवशक्त्योः सामरस्यावस्थाधिष्ठानशून्यत्वात् निर्निकेतपथ उच्यते। तो सामरस्यावस्थायाम् आधेराधेयत्वभावः न भवति, सद्वितीयत्वाभावात्। तो तत्र निर्निकेतः, यद्वा चलाचलनिकेतश्च यतिर्यादृच्छिको भवेत्, तत्र निकेत इति स्थान इति चलं शरीरम्, अचलं हृदयादि आकाश, हृदयाकाशः। चलाचलनिकेतश्च यतिर्यादृच्छिको, तद् निकेत इति पदेन अयमावसथो यमावसथो यमावसथः, तत्र निकेत इति पदम् उपनिषत् सिद्धान्ते तु निकेतः तत्र भवति वसतिः, यत्र स्थियते निकेतः। लोकरूढ्यापि निकेतः इति निवासपर्यायत्वेन स्वीक्रियते। प्रपञ्चशून्यत्वाच्च शून्यधामपदेनापि तदैव अभिधीयते। तो निर्निकेत इति शून्यं, तत्र आधाराधेय विभागशून्यत्वात् शून्यम्, और यत्र सामरस्यं तत् सन्निकेत इति इत्यस्य व्याख्या प्राक्तनेषु श्लोकेषु जाता। तस्मात् च उत्थितायाः शक्तिर् आद्यः स्पन्दः इच्छाशक्तिम् अनुसृत्य च क्रियापरा पराशक्तिरेव रवं नादाख्यमधिष्ठाय तद्वारीकृत्य जगद्रूपेण विजृम्भता इति इमम् आगमोक्तमर्थम् आश्रित्य साम्प्रतं मातरं स्तौति। उत्थितस्य उत्थितायाः शक्तिराद्यः स्पन्दः, शिवादुत्थितायाः अर्थात् तत्र शिवः स्वातन्त्र्यशक्तेः उच्छलितायाः स्वातन्त्र्यशक्तेः यत् विश्वादिरूपेण प्रसरः भवति, जगत् सृष्णोन्वेक्षः भवति, प्रथां प्राप्नोति। तत्र प्रथा नाम वामा ज्येष्ठा रौद्री अम्बिका इति रूपेण आश्यानदां प्राप्नोति। तत्र इच्छाशक्तिम् अनुसृत्य क्रियापरा पराशक्तिरेव, सा पराशक्ति अपि ज्ञानेच्छा क्रियाचित् परा इति रूपेण स्वात्मानं पंचधा विभजन पराशक्तिरेव आपाततः भवति इति अस्य महत्शास्त्रार्थः को शिव शैव परिभाषा ग्रन्थे वर्तते। सा स्वातंत्र्यशक्तिरेव इच्छा क्रिया ज्ञानादि रूपेण स्वात्मानं विभजति, और सा एव क्रिया, सा इच्छा शक्ति स्वतः परमेश्वर अविनाभाव भूता सती नादाख्यम अधिष्ठाते, रव रूपेण नादाख्यम अधिष्ठाय तद्वारीकृत्य जगद्रूपेण विजृम्भता इति इमम् आगमोक्तम् अर्थम् आश्रित्य साम्प्रतं मातरं स्तौति। स्पन्दमाद्यमनुकुर्वती शिवे स्पन्दमाद्यमनुकुर्वती शिवे निर्निकेतनपथोत्थिता गुणैः निर्निकेतनपथोत्थिता गुणैः शून्यधाम वससि त्वमिश्चितः शून्यधाम वससि त्वमिष्टितः प्रागधिष्ठितरवा विजृम्भसे। प्रागधिष्ठितरवा विजृम्भसे। रवाकारेण विजृम्भसे। इदानीं आद्य स्पन्दम् अनुकुर्वति। आद्यस्पन्दस्य अनुकारः कथं भवति? आद्यस्पन्दस्य अनुकारः अस्य विषये उच्यते क्व स्पन्दकारिकादौ तत्र द्रुतपाठे दरदर्शने और अतीव
किं भवति दरदर्शने आद्यस्पन्दम् अनुकुर्वति। आद्यस्पन्दस्य अनुकारः किम्? अतिक्रुद्धः प्रहृष्टो वा किं करोमीति वा स्मृशन् धावन् वा यत् पदं गच्छेत् तत्र स्पन्दः प्रतिष्ठितः। स्पन्दम् आद्यम् अनुकरोति यद्वा आद्यस्पन्दम् अनुकरोति। पदव्यत्ययेन आद्यस्पन्दम् अनुकरोति। आद्य इच्छाया प्रथमा त्रुटिः सा इदानीं दरदर्शनादिदशासु दरदर्शन चरमोत्सर्गः चरमधातु उत्सर्गः द्रुतपाठः और अतिभय अतिभीतः इत्यादि अतिभीतादि अवस्थासु तस्य हृदये ज्ञानेच्छा क्रियाणाम् ऐकलौल्यं भवति। तत्र भवति आद्य इच्छेच्छाया प्रथमा त्रुटिः। तत्र या या यत् स्पन्दनं स्पन्दनम् इदान सा इच्छाया प्रथमा त्रुटिः एषु आसु अवस्थासु सा एव त्रुटिः अनुवर्तते। तो तत् अद्यस्पन्दनम् अनुकुर्वति हे शिवे निर्निकेतन पथोत्थिता गुणैः शून्यधाम वससि। तो इदानीमपि तस्य अनुकारेण निर्निकेत पथे पथे पथात गुणानां यद गुणातीता अवस्थायां निर्निकेत अधिष्ठान आधाराधेय अधिष्ठान अधिष्ठानाध्यस्त भेद वर्ज्यम या वर्ज्या या स्थितिः शून्यधाम निर्निकेत पथः तेन वर्तमना गुणैः यद शून्यधाम भवति तत्र भवत्या निवासः भवति। हृदये त्वमिष्टित इष्टितः प्रागधिष्ठितरवा विजृंभसे। प्रागधिष्ठितरवा पुरा सृष्टेः आदि समये शिशुक्षोन्मेष उदय समये या इच्छाया प्रथमा त्रुटिः उदिता सा एव त्रुटिः इदानीमपि रवात्मना नादात्मना भवति सर्वेषाम् एतेषां हृदये ईदृशेषु अवस्थासु ईदृशीम् आपन्ना तत्र दीक्षित विषयकम् एतत्। ये सर्वेषामपि दरदर्शनादौ द्रुतपाठादौ इच्छायाः प्रथमा त्रुटिर्नाविर्भवति। यः गुरुक्रमात् सकृदेव इच्छायाः प्रथमा त्रुटिः इदानीमपि मम हृदये विराजमानाः इति ये गुरुक्रमात् जानन्ति यैः सकृदप्यनुभूतम् ते अति क्रुद्धा अति उपद्रुताः दरदर्शनाः चर्मधातु विसर्गावस्थायाम् एषु ज्ञानेच्छाया त्रयाणाम् ऐकलोल्यम् येषां हृदये सा एव प्रथमा त्रुटिः इदानीमपि आविर्भवति। धावन वा यत्पदं गच्छेत् तत्र स्पन्दः प्रतिष्ठितः। तो स्पन्दमाद्यमनुकुर्वती शिवे अनुकारः आद्यस्पन्दस्य इदानीमपि साधक हृदये एतेषु द्रुत पाठादि दशासु तस्य अनुकारः भवति। तस्मादुत्थिता सर्गानुकूल क्षोभात वैषम्यं प्राप्ता सती तु स्वस्याः आनंद आद्यस्पन्दमिच्छा शक्तिम् अनु पश्चात् गुणैः सत्वरजतमो बहुभेदं प्रपंचं कुर्वति करिष्यन्ति सति वर्तमान समीप्ये लट् अधिष्ठितरवाः अधिष्ठितनादा सति जगद्रूपेण विजृम्भसे विस्तारं प्राप्नोषि। नादस्य अपि सर्वजगद्व्यापकत्वं भवति। नादः तत्र नाद एव उत्तरोत्तर भूमिकासु नादांत और शक्ति और व्यापिनी आसु दशासु नाद एव सर्वव्यापकः। नादेन सर्वम् अधिष्ठीयते। तत्र सर्वव्यापकत्वं केवलं देशतः एव व्यापकत्वं न भवति, कालतः अपि वस्तुतः अपि सर्वव्यापकत्वं। तत् सर्वव्यापिनी व्यापिनी दशायां शक्तिदशायां व्यापिनी दशायां स एव नादः स एव आद्यः नादः। तर्हि प्रोक्तम् आद्यस्पन्दस्वरूपी प्रतयति सकृदोङ्कारशुण्डक्रियात्। सकृतनादे आनन्तर्यं यावर्तयितुं सकृत् प्रोक्तम्। एक एव नादः। अत्र सकृदिति सदा इति अर्थः व्याकरणसम्मतं वा? एव आचार्य सकृत् एकवारमेव प्रायशः गृह्यते। भवद्भिरेव उक्तं शाश्वतोक्तं सकृत् शब्देन ग्राह्यम् इति पूर्वम् उक्तं भवद्भिः कक्षायां। तर्हि अस्तु।
ने शास्त्राय लिखितमासीत् शास्त्रे लोकरूढ्या तु सकृत् नाम एकवारमेव त्रीणि एतानि सकृत् सकृत् गुरु कृताः गुरुपदेशादि त्रीणि एतानि सकृत् किन्तु अत्र प्रसङ्गवशात् सकृत् नाम सदैव सकृत् नाम एकवारम् उदिते सति पुनः तस्य यतोहि नैव अस्तं न भवति एव तो सकृदुदयः अपि तदेव तदेव प्रपन्नाय इत्यर्थः साक्षात् जी तवास्मि इति च याचते अभयं सर्वभूतेभ्यो ददाम्यति अत्र तु सकृत् इति पदम् एकवारमेव प्रोक्तम् एकवारमेव सर्वतो भावेन यः मम शरणापन्नः स सर्वेभ्यः भूतेभ्यः अभयं प्राप्नोति इति भगवतः वचनं किन्तु अत्र सकृत् इत्यस्य अर्थः तस्य सकृत् वा भवति सकृत् अर्थः अच्छा उपनिषत्सु यत् प्रोक्तं तदेव सौम्येदमग्रे आसीत् तो सत् नाम त्रिकालाबाध्यत्वाभावः सत्यम् आसीत् इति केवलम् अनुकारः आसीत् शाश्वतमेव यदि त्रिकालाबाध्यं तर्हि आसीत् इति पदं विसङ्गतम् एव कुत्र उक्तम् आसीत् नाम आसीत् केवलम् औपचारिकमेव भवति तत्र बोधा इष्यबोधाय शिष्यबोधाय आसीत् एवं यहापि इहापि सकृत् नाम सकृत् विभातोऽयमात्मा अथ नित्य प्राप्तस्य आत्मनः यावत् अनात्मनि आत्मविभ्रमः नापगच्छति तावत् एव सकृत् विभातत्वं नो चेत् सदैव विभातत्वं सत्यम् आचार्य तस्य तावदेव सदैव तो वर्तमान सामीप्ये लट् अधिष्ठितर्वा अधिष्ठितनादा सति अधिष्ठितनादा नादात्मना परिणतं भगवत्याः यद् रूपं तद् एव स एव रूपं जगद्रूपेण विजृम्भसि विस्तारं प्राप्नोषि तत्र जगत् इति मन्ये शाब्दी सृष्टि व्यपेक्षया प्रोक्तम् सच्चिदानन्दविवात् सकलात् परमेश्वरात् आसीत् शक्तिः ततो नादः नादः नादात् बिन्दुसमुद्भवः बिन्दुः भवति आर्थिक सृष्टिः प्रकाशाध्वा नादः भवति विमर्शाध्वः तो विमर्शाध्व रूप जगत् एवं विजृम्भते विजृम्भसे सम्बुध्यन्तं भवति एव जगद्रूपेण विजृम्भसे विस्तारं प्राप्नोति आगमशास्त्रे मातुः पञ्चवाः शरीरत्वं मुक्तं तेषु पञ्चसु प्रथमा वामेश्वरी वामेश्वरी वामकेश्वरी वामेश्वरी वामा ज्येष्ठा रौद्री अंबिका इति एतेषामेव विपेक्षया वामेश्वरी यदुक्तं महानय प्रकाशे पंचम उदये चतुर्थ श्लोक व्याख्यायां प्रथम स्पंदो यः परतरचित रूपात् देवी रूपात् सा वामेश्वरी प्रथम स्पंदः वामेश्वरी वामा ततो घनीभूतः सः प्रथम स्पंदः कल्लोलतामाप्तः कर्णेषु द्वारेषु पतितः खेचरी शब्द व्यपदेशो द्वितीयः तो मन्ये ज्येष्ठा भवति द्वितीयः ततोपि स्थूलतया कृतपादप्रसारको विषयं ये कृतपादप्रसारको विषयं भजन् कृतपादप्रसारकः तत्र ये भिक्षुपादप्रसारणन्यायेन आदौ विषयं शब्दस्पर्शरूपरसगन्ध इत्यादि रूपेण तत्र प्रमात्र प्रमेय भागेन प्रमेयांश विस्तरः यद्भवति तस्य प्रसारात्मकः विषयं भजन भूचरी शब्द व्यपदे अच्छा भूचरी शब्द व्यपदेशो भवति इति तृतीयः कर्णेषु पतितः खेचरी प्रथमः वामेश्वरी तत्र वामेश्वरी खेचरी अच्छा ये पंच वामेश्वरी खेचरी गोचरी भूचरी इति व्यपदेशो तृतीयः तत्र स्थानभेदेन विषयम् आत्मसात् कृत्य अन्तर्बहिरूपभावेन मध्यमां भूमिम् अवाप्त संहारभक्षिणी व्यपदेशो दिग्चरी पदेन व्यपदेशः चतुर्थः अन्तर्बहिस्थान स्पर्शेन तु लोकयात्रां पारयन् रौद्रेश्वरी गोचरी इति च निष्कल सकल कारणा स्पर्शेन निरूप्यते स च पंचमः तत्र पंचवाहात्मकः यत् भगवत्याः रूपं तत्र
वामा ज्येष्ठा रौद्री अंबिका और पंचमः किं भवति परा नहीं वामा ज्येष्ठा रौद्री अंबिका इति पंचधा विभागः तत्र वामादिक्रमाणां वामादीनां अत्र येषु खेचरी भूचरी गोचरी भूचरी खेचरी भूचरी और दिग्चरी इत्यादि इति पंचरूपेण प्रसरः समन्वयः क्रियते पंचानां तविहं मातुः पंचवाहात्मकं बभुः पंचविश्लोकैकुलकेन यथाक्रमं विवृण्वन् मातरं स्तौति। तो इतः अग्रे खेचरी आदि पंचधा विभक्तं रूपं भगवत्याः पंचधा विभक्तं रूपं अंतर्बहि भावेन अग्रे स्तूयते एभिः श्लोक पंचश्लोकैः पठ्यतां जी भवी जी चिच्चमत्कर्णरूढ निर्भरा चिच्चमत्करूढ निर्भरा त्वं पुरा स्फुरसि सैव खेचरी त्वं पुरा स्फुरसि सैव खेचरी रूपसंग्रहणदर्शितैषणा रूपसंग्रहणदर्शितैषणा तेजसा स्वरसवाहिनाम्बिके तेजसा स्वरसवाहिन्याम्बिके देवि नैकविषयोद्यमस्फुटा देविनैकविषयोद्यमस्फुटा रोहिणी भवसि वै रोहिणी भवसि स वै भूचरी रोहिणी भवसि सैव भूचरी स्पर्शसंग्रहणनित्यसम्मुखी स्पर्शसंग्रहणनित्यसम्मुखी स्वहितामजहति स्वभावजाम् त्वयिदितामजहति स्वभावजाम् प्रत्यगात्मनिदृशो वकुञ्जना प्रत्यगात्मनिदृशो वकुञ्चना विश्वमन्नमुदरे वितन्वती विश्वमन्नमुदरे वितन्वती ग्रस्य संहृतिमुखेन दिक्चरी ग्रस्य संगृतमुखेन दिक्चरी सैव देवी रसचर्वणोन्मुखी सैव देवी रसचर्वणोन्मुखी प्राप्तचित्तमुखतोदितस्थुषी प्राप्तचित्तमुखतोदितस्तुषी स्वस्वरूपमनिकेतमञ्जसा स्वस्वरूपमनिकेतमञ्जसा रौद्रभावकृतबाह्यजृम्मणा रौद्रभावकृतबाह्यजिह्वणा गोचरी त्वमसि गन्धहारिणी। गोचरी त्वमसि गन्धहारिणी। तो एवं पंचभिः किं प्रोक्तम् पंचभिः भगवत्याः पंचधात्मकं स्वरूपं पंचविधः भगवत्याः पंचवाहात्मकं शरीरं प्रतिपादितम्। तो अद्य सर्वादौ किं खेचरी इत्यस्य निरूपणम् अस्मिन् श्लोके क्रियते। चित्चमत्कर्णरूढनिर्भरा चिति चमत्कर्णं चमु अदने चमु चमत्कारः भवति। चमत् नाम चमु अदने अदनार्थ धातु भक्षणार्थ धातुर्भवति। चित् चमत्कर्णरूढ निर्भरा चित् चमत्कर्ण चैतन्यं चैतन्येन चैत्य अंशं चिदा चैतन्यांशम् अश्नीयते चित् चमत्कर्ण तस्मिन् आरूढ निर्भरा त्वं पुरा स्फुरसि सर्वादौ यत्तव रूपं स्फुरति तस्य नाथ स्फुरसि सा कीदृशी स्फुरसि खेचरी रूपेण रूपसंग्रहण दर्शितैषणा रूपसंग्रहण दर्शितैषणा रूपसंग्रहण रूपादि ग्रहणादि ग्रहणानि इंद्रियाणां विषयं प्रति यत् ऐषणा पूर्वकं तेषां ग्रहणस्य या ऐषणा भवति इच्छा भवति तेजसा स्वरसवाहिनाम्बिके तेजसा स्वरसवाहिना तेजसा यत् रूपादि रूप संग्रहण रूपादि तेसन रूप तेजसः वह्नेः तेजसः गुणं भवति रूपं तो तस्य तेजसा तेजसात्मिका सति भवत्या रूप संग्रहण इत्यादि ऐषणा या भवति वर्तते यद्वा जनेषु वर्तते बहिर्मुख प्रसर हेतुभूता तत् भवति एव दर्शितेषणा रूपाणां रूपवतां पदार्थानां यत् करणैः संग्रहणं सम्यग्रहणं भवति तस्मै दर्शितेषणा दर्शिता ऐषणा इच्छा यया सा तथोक्ता त्वं सा एव
साइव आगमशास्त्र प्रसिद्धा खेचरी स्फुरसि इति। स्पष्टं भवति नहीं? लोई स्वामीचरण देखो चित चमत्करण ये खेचरी त्वं पुरा स्फुरसि सैव खेचरी पुरा यद् भवत्याः रूपं स्फुरति स्फुरसि यद्रूपेण भवति स्फुरसि सा एव पुरा नाम सर्वादौ खेचरी भवति। आत्मन आकाशः सम्भूतः आकाशस्य गुणं किम्? खे आकाशे चरति इति खेचरी। तो सर्वादौ खेचरी भवति। सर्वादौ किं भवति? खेचरी खेचरी। सा खेचरी कीदृशी? चित चमर चमत्करण रूढ़ निर्भरा। चित्त चैतन्य चित शक्ति ही चिन्मात्रम चैतन्यम तस्य चमत्कारः चमुवदने चैत्य अदन अदन रूढ़ः चित् तस्य चमत्कारः भवति तस्य चैत्यांशम आत्मसात् करणं यत् तस्य कृत्यं रूढ़ तस्मिन् निर्भरा। चित चमत्करणं चैत्यांशम स्वस्मिन् चिति प्रविलापनं यत् प्रविलापन परा प्रविलापन प्रवण निर्भरा या त्वं सर्वादौ स्फुरसि सा तव रूपं खेचरी इति नामधेयः। तो तया तस्मिन् किं भवति? रूप संग्रहण दर्शितैषणा। तत्र खेचर्यां यदानीं स्वरसेन प्रभता उन्मुखी भावः यदानीं भवति विषयेषु स्वारस्येन विषयाणि अत्र श्रूयताम्। अत्र आगमशास्त्रे इन्द्रियत विषय इन्द्रियादि निरोधजन्यं किमपि न भवति। इंद्र विषयेषु धावमानानाम् इन्द्रियाणाम् इन्द्रियेभ्यः तत्तद् विषयग्रहण योग्यता अस्तु इति आवाहनम्। विषयेन्द्रिय सन्निकर्ष व्यवच्छेदनम् आगमिकाः न इच्छन्ति। तस्य अनावृत रूपत्वात् न निरोधोऽस्ति कर्हिचित्। इन्द्रियाणां स्वरसतोऽपि स्वस्व शब्द स्पर्श रूप रसगंधादिषु इन्द्रियाणां यत् यत् ग्रहणं भवति स्वरसतोऽपि केनापि अप्रेरितेन सा इच्छा सा प्रथमस्पंद रूपा सा इच्छा शक्तिः वामकेश्वरी रूपेण स्फुरति। वामानां भवति मनोहरम् अतीव रमणीयं। सा वामा वामेश्वरी रूपेण का भवति? खेचरी। तो रूप संग्रहण दर्शितेषणा रूपादौ यत् इन्द्रियाणां प्रवृत्तिर्भवति तस्मिन् रूपादि ग्रहण योग्यता न एषणा इच्छा या रूपादीनां शब्दस्पर्श रूप इत्यादीनां ग्रहणे मनोभूत श्रोतृत्वक्चक्षुजुभारसना घ्राणादिषु या इच्छारूपेण वर्तमाना भगवती तद सा इच्छारूपेण भगवती वर्तमाना सा अपि भगवत्या भवत्या एव रूपं दर्शितेषणा तेजसा स्वरसवाहिनाम्बिका। तो स्वरसवाहिना तेजसा यदरूपरहण अत्र अन्यथा विग्रहणं भवति। तत्र एवं शब्द संग्रहण दर्शितेषणा अत्र किं भवति? तेजसा स्वरसना न यदि शब्द संग्रहण दर्शितेषणा शब्दग्रहणे या एषणा रूपेण भवत्याः भगवत्या दर्शनं भवति तर्हि किं भविष्यति? व्योम्ना आकाशेण स्वरसवाहिनाम्बिके। यत्र स्पर्श संग्रहण दर्शितेषणा तत्र किं भविष्यति? भोजनि वायुना स्वरसवाहिनाम्बिके। यत्र रस संग्रहण दर्शितेषणा रसादीनाम् एषणां विना रसस्य न भविष्यति। रस संग्रहण दर्शितेषणा अपां रूपेण स्वरसवाहिनाम्बिके। गंध संग्रहण दर्शितेषणा भूम्ना स्वरसवाहिनाम्बिके। पंच तत्तत् विषयाणां ग्रहणे या एषणा भवति तद्भवति भगवत्याः खेचरी रूपेण या वामकेश्वरी रूपेण वर्तमाना या वामकेश्वरी रूपेण इच्छाशक्तिरेव तत् भवति। इच्छाशक्तिः
यदि न स्यात् तत् कः प्राण्यात् कः जीवेत तत्र एषणायाः सती एव विषयेषु विषयाणां ग्रहणयोग्यता भवति, ग्रहणे एषणा भवति। ततस्वरसवाहिना विषयेषु स्वरसेन प्रवहता उन्मुखी भवता तेजसा चेद्रूपेण प्रकाशेन या त्वं रूपसंग्रहणदर्शितेषणा रूपाणां तत्र अग्रे एकैकं कृत्वा शब्दस्पर्शरूपरसगन्ध इत्यादीनां दर्शितेषणा ग्रहणस्नित्यसम्मुखी इत्यादि रूपेण भवति भगवत्याः तत्तत्स्वरूपस्य निर्वणम्। प्रथमे खेचरी रूपेण वामकेश्वरी रूपेण भगवती विराजमानाः तत्र रूपसन्दर्शन ग्राहितेषण रूपसंग्रहण दर्शितेषण। तो परतरचित रूपाया देव्या प्रथमस्पंद रूपा वामेश्वरीं त्वगवृत्तिम् अनुपतिता। रूपग्रहणं कस्य भवति? खेचरिया खेचरिया। और प्रथमस्पंद रूपा वामेश्वरी त्वगवृत्तिम् अनुपतितायाः तस्या च रूपग्रहणोन्मुखत्वे चक्षुवृत्तिम् अनुपतितायाः खेचरी शब्द व्यपदेशम्। यत्र खेचरी इति पदेन चक्षुवृत्तिं रूपग्रहणम् औन्मुख्ये खेचरी रूपेण भगवती किं भवति? वर्तमाना। स्वरूपं च निर्वर्ण्य तस्या एव स्वाभाविकीं स्वैरिताम् आप्तायाः। स्वैरितां स्वातन्त्र्यशक्तिः सर्वेषामेव वामा ज्येष्ठा रौद्री अंबिका इत्यादीनां स्वातन्त्र्यशक्ति एव मूलभूता। अतैव स्वैरितां स्वातन्त्र्यमाप्तायाः अहमेव वातैव प्रवाम्यारभमाणा बहुनानि विश्वा। स्पर्शग्रहणोन्मुखत्वे त्वग्वृत्तिम् अनुपतितायाः भूचरी शब्द व्यपदेश्यं स्वरूपं निर्दिदीक्षन्। एकनवतितमे श्लोके रूपग्रहण एषणावती खेचरी व्यपदेशः वामकेश्वरी देवी वामेश्वरीं उपवर्ण्य इदानीं भगवत्याः भूचरी शब्द व्यपदेश्यं स्वरूपं निर्दिशति। तत्कीदृशं? हे देवी नैकविषयोद्यमस्फुटा रोहिणी भवसि सैव भूचरी। नैकविषयोद्यम एकाधिकाः एकाधिका विषयेषु उद्यमस्फुटा। तत्र आदौ चाक्षुषस्यैव प्राधान्यम्। चाक्षुषं चन्दनं दृष्ट्वा एव सुरविचन्दनम् इति अनुमीयते। चक्षुषा एव गन्ध रस इत्यादीनां घ्राणं भवति। तो तत्र चाक्षुषं रूपं नैकविषयोद्यमस्फुटा रोहिणी भवसि सैव खेचरी। सा एव तत्र भूचरी खेचरी गोचरी दिक्चरी दशामापन्ना भवति। नाना रूपा न भवति। एकायाः एव भगवत्याः गोचर्यादि रूपेण एका एव भगवती अभिव्यज्यते। रोहिणी भवसि सैव भूचरी स्पर्श संग्रहण नित्य सम्मुखी स्वैरिताम जहति स्वभावजाम। स्वैरिताम अपरित्यक्त स्वभावजाम स्वैरिताम। वस्तुतः सा एव स्वातंत्र्य शक्ति वामे वामा ज्येष्ठा रौद्री अंबिका रूपेण यद्वा खेचरी भूचरी घूचरी दिक्चरी इति रूपेण एका एव वर्तमाना सा एव इच्छाशक्ति। अतएव स्वैरिताम अजहति। स्वैरिता नाम स्वातंत्र्यम हि तत्र स्पर्शग्रहण नित्य सम्मुखी तत्र कयाचित् प्रेरितया कयाचित् प्रेरणेन एवं न भवति। भगवत्या रूपादीनां प्रति ग्रहणेषणा तन्न भवति। स्वैरेण स्पर्श संग्रहण नित्य सम्मुखी स्वैरिताम जहति स्वभावजां भूचरी दशामापन्ना भवति रोहिणी रूपेण। अत्र वामा तदनन्तरं रोहिणी स्फुट आरोहिणी वा इत्यपि भविष्यति। अस्य अर्थः नैकविषयोद्यम स्फुटा रोहिणी तत्र तत्तत् विषय सन्निकर्षम् आरुह्य। अत्र रुह धातु पुरापि रूढी इति लिखितं। तत्र रूढी नाम चित्चमत्करणम् आरुह्य या वर्तमाना। इहापि नैकविषयोद्यम स्फुटा रोहिणी भवसि सा भवति भूचरी। स्पर्श संग्रहण नित्य सम्मुखी स्पर्श तत्र अग्रे तु स्पष्टं स्वैरिताम जहति स्वभावजम्।
अस्य टीकायां हे देवी यातुं नैकविषयोद्यमस्फुटारोहिणी नैका अनेकै ये विषयाः तेषु तद्ग्रहेणेषु य उद्यमो व्यापारः तंस्फुटारोहिणी असन्दिग्धमारूढा तादृशोद्यमवती इति यावत् सैव त्वं स्वभावजां सहजां स्वैरितां चाञ्चल्यम् अत्र अस्य स्वातन्त्र्यम् इति स्थाने चाञ्चल्यम् अर्थः कृतम् विषयग्रहणलौल्यम् इति यावत् चाञ्चल्यं विषयाणां प्रति विषयेन्द्रियसन्निकर्ष हेतुः भूता या इच्छाशक्तिः इत्येव इच्छाशक्त्याः शक्तेः चाञ्चल्यम् विषयग्रहणलौल्यम् अजहति स्पर्शसङ्ग्रहणनित्यसम्मुखी अजहति अपरित्यज्य नो चेत् विषयेन्द्रियसन्निकर्षः एव न स्यात् स्पर्शसङ्ग्रहणत अजहति इत्यस्य विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोप्यस्य परं दृष्ट्वा निवर्तते अत्र आगमिक प्रासंगिको अर्थः भवति रसवर्जं रसोप्यस्य परं दृष्ट्वा निवर्तते ये रसवर्जम् अन्नं ब्रह्मा रसो विष्णुः भोक्ता देवो महेश्वरः एवं भुञ्जानः भोक्ता एव भोग्यरूपेण सदा सर्वत्र अवस्थितः रस रसिकः और रस्यत्वं रस्यत्वाकृतिम् आपन्ना एका एव संविद् वर्तते इति यः जानाति तस्यैव परं दृष्टिः तं परं दृष्ट्वा निवर्तते तत्र तस्य भुंसभुञ्जानो न लिप्यते नो चेत् केवलं विषयेन्द्रियसन्निकर्ष विच्छेदमात्रेणैव कार्यं प्रचलेत् चेत् तर्हि तत्र ये मूकानां बधिराणां तत्र तु स्वभावतः निसर्गत एव विषयेन्द्रियसन्निकर्षविच्छेदः वर्तते तो येषाम् आसन्नसिद्धिः न भविष्यति इमे कथं सिद्धा न स्युः अत एव तत्र रसवर्जं रसोप्यस्य परं दृष्ट्वा निवर्तते भगवत् व्यतिरिक्तम् आत्मव्यतिरिक्तं भोक्तृभोग्यविभागे तस्य परमास्पदत्वं येति एवं रसस्य निवृत्तिर्भवति और निराहारस्य देहिनः किमपि अभुञ्जानः आस्वादव्रतिनः तत्र रसास्वादन एषणा भगवत्या तर्हि भगवती रस अत्र स्तूयते महाकविना अदेव सूक्ष्मं भावम् अवलम्ब्य भगवती स्तुता विषयेन्द्रियाणां प्रति प्रेरकत्वं भगवत्या एव भवति तत्तद्विषयेषु यत् विषयेन्द्रियसन्निकर्षे कि मोहिताश्चैव मोहमेषन्ति चापरे तामुपय्य महाराज शरणं परमेश्वरे तो सर्वेपि पराञ्चिखानि व्यतिरणित स्वयंभूना सर्वे जनाः पराञ्चिखानि व्यतिरणित स्वयंभू अस्य उत्तरार्धः किं वर्तते शर्ममहाभाग तस्मात् पराङ् पश्यति पश्यति नान्तरात्मन् कश्चित् धीरः जगात्मैक्षत् अमृतत्वम् तत् कथं भवति स्वयंभू पराञ्चिखानि व्यतिरण कथं व्यते यदु पराञ्चिखानि शब्दस्पर्शरूपरसगन्धादिरूपेण तत्र खेचरी भूचरी गोचरी दिक्चरी इति रूपेण वामाज्येष्ठा रौद्री अंबिका इति रूपेण स्थिता भगवती विषयान् तत्तद् विषयानां प्रति प्रेरयति विषयग्रहणलौल्यं भगवत्या जन्यते नो चेत् सर्वोऽपि जात एव योगिनः समाहितान्तःकरणाः अनिरुद्धवृत्ताकाः भवेयुः स्वभावतः बहिर्मुक्तैव अस्ति आचार्य स्वभावतः जीवस्य बहिर्मुक्तैव अस्ति गुरुकृपया प्रत्यगात्मा भवति कश्चित् कश्चित् धीरः प्रत्यगात्मानमैक्षत् कश्चित् धीरः तत्र गुरुकृपया यद्वा भगवत्या कृपया भगवत्या गुरुः अपि शक्तिरूपेण तत्तत् आकारतां प्राप्तः शिष्याणां बहिर्मुखप्रसरं व्यावृत्य स्वमहिमनि स्थापयति सम्मुखी उत्युक्ता सती भूचरी शब्द व्यपदेशा भवसी अतस्त्वची स्पर्शग्रहण शक्ति रूपां त्वां प्रणतोऽस्मि इति गम्यते निस्सारमेतदखिलं तद्हृदे यते स्यात् त्वं चेतनासि पुरुषे पवने बनं त्वं स्वादुतासि सलिले शिखिनि त्वमुष्मा तत्तादृशं
अधस्त्वचि स्पर्श ग्रहण शक्ति रूपाम त्वाम प्रणतोस्मि। त्वचि स्पर्श ग्रहण शक्ति किम नामधेया बॉबी भट्टजी? भूचरी। किं भवति? भूचरी भूचरी। जी। अथ यदा वामेश्वरी एव खेचरी भूचरी भावम् अतिक्रम्य सहजां स्वैरितां अजहत्। यत् स्वैरिता इत्यनेन चाञ्चल्यं, तत्र स्वरिता चाञ्चल्यरीव स्थूलपक्षे यदि प्रोक्तं कविना रुहचटुलचक्षुर्विजयते विजयते विजयसे रुहचटुलचक्षुर्विजयसे, तत् रुहचटुलचक्षुः इति उत्तमनायिका विषये नैवोपपन्नं। कथं दिनेश महाभाग गर्ग जी? इस बार पता है। रुहचटुलचक्षुः विजयते। चटुलचक्षुः इति भगवत्याः किं ये उत्तमनायिकायाः भवति किं चटुलचक्षुः इति उपमा? जी चतुर्चक्षु पश्यामि जी। चटुलचक्षुर्विजयते। चटुलचक्षुः तत्र उत्तमनायिकायाः न भवति। तो तथापि भगवत्याः स्तवने उक्तं केनचित् आचार्य अत्र भवति चाञ्चल्यं स्वैरिता सहजां स्वैरितां तु। तत्र स्वैरिता सहजभावः तु भगवत्या भवति गाम्भीर्यमेव। सदा परमेश्वराकार ध्यानस्तिमितलोचना इत्येव भवति। सो पत्युः ध्यानपरायणा नायिका तत्र मन्यते किम् उत्तमा प्रौढा नायिका मन्यते विदग्धा। या पत्युः मुखमात्रम् अवलोकयति तस्य मुखमेव तावत् सा या स्मरति सा उत्तमा नायिका भवति। एवं भगवत्याः परमेश्वर मुखालोक ध्यानस्तिमितलोचना ध्यानस्तिमितलोचना तादृशी स्तिमितलोचना ध्याने भगवत्याः ध्यानेन परमेश्वर मुखालोक ध्यानस्तिमितलोचना भवति उत्तमा नायिका। अत्र सहजां स्वैरितां यदि स्वैरिता इत्यस्य अर्थः चाञ्चल्यं क्रियते तो तत्र तु भगवत्याः स्वैरिता नाम सहजा एव भवति। तर्हि तु किं स्वैरिणी नायिका इति तु विसङ्गतम् अस्मिन् प्रसङ्गे। स्वैरिता स्वातन्त्र्यशक्ति सहजा सहैव या स्वातन्त्र्यशक्तिः परमेश्वरस्य इच्छा स्वातन्त्र्यशक्तिः ज्ञानेच्छा क्रियादिरूपेण या प्रसृता सा भवति स्वैरिता। स्वैरिता नाम इच्छा स्वातन्त्र्यशक्ति। अजहति स्वातन्त्र्यशक्तिम् अपरित्यज्यमानाः प्रत्यगात्मनो दृष्टिम् अवकुञ्च्य। रसचरवणोन्मुखी रसचरवणं तत्र दृष्टिम् अवकुञ्च्य रसचरवणोन्मुखी रसनेन्द्रियवृत्तिपतिता तदा सैव विश्वं संहृतिरूपेण मुखेन संग्रस्य। यत्र अलङ्ग्रास इत्यस्यापि यदा चतुर्षु क्रमेषु उद्योगावभासन चरवणालङ्ग्रास इति चतुर्षु चत्वारः अवस्थाः आगमशास्त्रे प्रतिपादिताः। तत्र एनमपि आगमप्रक्रियाम् उद्दिश्य अपि भगवत्याः स्तवनं भवति। अग्रे सर्वान्ते वक्ष्यति यदि आगमशास्त्रे निष्णाता न सन्ति तेषां कृते दासजल्पितं भगवत्याः प्रसादनाय किमपि स्तुत्यादिमिषेण मया यत् प्रणीतं तत् साफल्यं भजतु। किन्तु अस्मिन् यत् स आगमशास्त्रं संगृहीतं तत् आगमशास्त्रैक गम्या आगमशास्त्रोक्त प्रक्रियाभिः साक्षात्कार्या भगवती एव अस्याः किं चिद्गगनचन्द्रिकायाः मुख्य प्रतिपाद्या वर्तते। तो ये संहृति रूपेण मुखेन संग्रस्य तत्र उद्योगः जातः अवभासः जातः। इदानीं चर्वणम् अस्मिन् श्लोके सैव देवी रसचर्वणोन्मुखी। चर्वणम् अग्रे अलङ्ग्रास हठपाग इत्यादीनाम् अग्रिमेषु श्लोकेषु निरूपणं भविष्यति और अस्य विचारः श्वः करिष्यामः। ओम नमो अहं पदार्थाय लोकानां सिद्धि हेतवे सच्चिदानंद रूपाय शिवाय परमात्मने। ओम नमः शिवाय सततं पंचकृत्य विधायिने
चिदानंद घन स्वात्म परमार्थावभास।